నమస్తే ఇన్నాళ్ళు నన్ను సపోర్ట్ చేస్తూ ఎంకరేజ్ చేస్తూ మీ ప్రేమని నాకు అందిస్తున్న ప్రతి ఒక్కరికి కృతజ్ఞతలు అలాగే ఈ వీడియో కూడా ఖచ్చితంగా మీకు ఉపయోగపడుతుంది లైక్ షేర్ అండ్ సబ్స్క్రైబ్ చేసి మీ సపోర్ట్ ని నాకు అందించండి అలాగే ఈ వీడియో పట్ల మీకున్న అభిప్రాయాన్ని కమెంట్ సెక్షన్ లో కమెంట్ చేసి తెలియచేయండి ఇప్పుడు వీడియోని చూద్దాం सोम वृष्टियम् भवाजस्य ॐ ओम् दधिक्रावण्योकालम् जृष्णो रश्वस्य वाजिनः सुरभिनो मुखाकरत्रिणः योगुम् चितारिषत ओम् घृतम् निमिक्षरे घृतमस्य योनिर्घृते श्रुतो घृतमवस्य

ओम आयने ते परायणे दूर्वारो हंत पुष्पिणे तदाच पुंडरी समुद्रस्य ग्रह गंधोदक पुष्पोदक स्नान समर्पयामि शुद्धोदक स्नान समर्पयामि शुद्ध मुखे आचमनीयम समर्पयामि समर नमस्करोमि उत्तरे निर्माल्यं विस्रस्य अभिषेकं कुर्यात् हरे ओम अभी रुद्राम बोलते आप सब लोग एक एक आके महाराज की मूर्ति के ऊपर पानी डाल के अपने अपने जगह पर बैठिए सब हाँ जल्दी जल्दी आइए

ೌಷಧೀ ನದಯತೋಣ

ृदाय वर्दने्षय प्रभरा मेमान सद्विपद चतुष्पे विश्व पुष्ट ग्रा अस्मतर मृणानोद्रयस्कृते क्षयदराय नमसा विधेमते वर जनुराय जे पिता तदावर्द्रणीतौ मानो महा पदमानो अर्भकम्क्ष पदमानो क्षज

పి్రీవాత విశిశక్రవర్దినోనాన్రక్షల వృధా తీర్థాన్ని ప్రచరం సర్గావంతో एतावन्तश्च भो यापुंसश्च दिशो रुद्रादित स्थिरे एषा पुंसहस्रयो जने मधन्नानि तन्मसे दपो रुद्रे छादे पृथिव्यायेऽन्तरिक्षे दिविजे चामन्दम् वातो वर्षमिषमस्ते छा दश प्राचीर्दश दक्षिणा दश प्रदेचेर्दशो दीचेर्दशस्ते चौरहस्ते कामृणयन् देयम् यश्वायश्च नो भोजम् वे

मथु मनुष्य मथु जनिष्य मथु वक्षा मथु मदिष्यांश्रोरेण मनुष्य बंद शोभा नन्दो ओं शादाशा ओम नमो भगवते दत्तात्रजाया स्मरणमात्र सन्तुष्टा महाभय महाज्ञानप्रदाय जनानन्दात्मने बालोन् मत्तपिषहच्चवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय सर्वकामप्रदाय ॐ भवबन्धविमोचनाय आम् असाध्यसाधनाय ह्रीम् सर्वविभूतिनाय रोम् असाध्याकर्षणाय अयम् वाक्प्रदायत्रय वशीकरणाय सौः सर्वमनः क्षोभणाय श्रीं महासम्पत्प्रदाय ग्रौ मण्डलादिभक्तप्रदाय राम चिरञ्जीविने वषट् वशी गुरो वशी गुरो वौषट् आकर्षय आकर्षयम् विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ख ख स्तम्भय स्तम्भय खेम् खेम् मारय मारय नह सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि गृहत् निवारय निवारय व्याधी विवाशय विनाशय दुःखम् हर हर दारिद्र्यम् मित्रा भज मित्रा भज देहम् पोषय पोषय तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ वराज विद्महे अत्र पुत्राय धीमहि तन्नो दत्तम् प्रचोदयात् ॐ oh, आ सत्ये नरदसा वर्तमानो निवेशयन्न मृतम् मर्त्यैश्चिरण्डेन सवितारथेन देवो याति दे भवना विपश्यन्न oh, आप्यायस्व समेतु ते विश्वतः सोम वृष्ण्यम् oh, अण्र्धादिवःपतिः पृथिव्या अयम् अवादम् प्रेतादं स जन्मते ओम् oh, उद्बुद्ध स्वाग्ने प्रतिजाग्रह्येण मिष्टाभू

अव्यम्पतिम् चाग्नये सुभूतम् यो देव्यानि मानसा जनोपुंसे अन्तर्विश्वानि विद्मना जगादे नो देवे रभटय आपो भवत् प्रीतये सया रभश्रवन्दनः कयान चित्र आववदो दे सदा वृद्धसखा कया जगस्थला प्रदा तेतत्नत्नन्न चेतवे पेशोपर्या अभेशसे समशघ्रजदह तपिरषा पुरुषः सहस्राक्ष सहस्रपादा सवोभिं विश्वतानत्ता अज्ञानिष्ठं दशान्गुलं यत् होतयच्च

गोविन्दाय नमः ओम् विष्णवे नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शङ्कर्षणाय नमः ॐ वासुदेवाय नमः तद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः

ॐ ब्रम्बकन्य इत्याह रावैतदाः उत्किरन्ते धरस्य लेप्सन्ते मोते दत्वाश्रयन्ते यथा जनयते भसम् करोते भाद्रजे वदत एष ते रुद्रभाग इत्याह निर्वत्ते